ॐ अथ श्रीचन्द्राष्टाविंशतिनामस्तोत्रम्। विनियोगः। ॐ अस्य श्रीचन्द्राष्टाविंशतिनामस्तोत्रस्य गौतमऋषिः, सोमो देवता, विराट् छन्दः, चन्द्रप्रीत्यर्थे जपे विनियोगः। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते, यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः, लोकप्रियः शुभ्रभानुश्चन्द्रमारोहिणीपतिः, शशी हिमकरो राजा द्विजराजो निशाकरः, आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः, जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः, नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः, तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं, ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते, यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः, लोकप्रियः शुभ्रभानुश्चन्द्रमारोहिणीपतिः, शशी हिमकरो राजा द्विजराजो निशाकरः, आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः, जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः, नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः, तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं, ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते, यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः, लोकप्रियः शुभ्रभानुश्चन्द्रमारोहिणीपतिः, शशी हिमकरो राजा द्विजराजो निशाकरः, आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः, जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः, नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः, तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं, ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते, यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः, लोकप्रियः शुभ्रभानुश्चन्द्रमारोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेत् चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि। शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत्। प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत्। प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत्। प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभोदीपो नामान्येतानि यः पठेत्। प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। ॐ चन्द्रस्य शृणु नामानि शुभदानि महीयते। यानि श्रुत्वा नरो दुःखान् मुच्यते नात्र संशयः। सुधाकरश्च सोमश्च ग्लौरब्जः कुमुदप्रियः। लोकप्रियः शुभ्रभानुश्चन्द्रमा रोहिणीपतिः। शशी हिमकरो राजा द्विजराजो निशाकरः। आत्रेय इन्दुः शीतांशु। रोषधीशः कलानिधिः। जैवात्रिको रमाभ्राता क्षीरोद्दाणवसम्भवः। नक्षत्रनायकः शम्भु शिरश्चूडामणिर्विभुः। तापहर्ता नभो दीपो नामान्येतानि यः पठेत् प्रत्यहं भक्तिसंयुक्तस्तस्य पीडा विनश्यति। तद्दिने च पठेद्यस्तु लभेत् सर्वं समीहितं। ग्रहादीनां च सर्वेषां भवेच्चन्द्रबलं सदा। इमं देवा असपत्नगुंसुवध्वं महते क्षत्राय महते ज्येष्ठाय महते जानराज्यायेन्द्रस्येन्द्रियाय। इममुख्यपुत्रममुख्यै पुत्रमस्यै विष एखवोमि। राजा सोमोऽस्माकं ब्राह्मणानागुं राजा। हरिः ॐ।